ओम खमापः पृथिवीं चैव ज्योतिषं वायुरेव च लोक संस्मृत मात्रेण वारिणा स्नापयाम्यहम्। इदं स्नानीयं भगवत्यै श्री दुर्गादेव्यै नमः। इदं शुद्धोदक स्नानीयं ओम भगवत्यै श्री दुर्गादेव्यै नमः। वस्त्र। हो गेलै। हाँ, चानन। ओम मलयाचल संभूतं नानागंध समन्वितं शीतलं बहुलामोदं चंदनं गृह्यताम इदम श्रीखंड चंदनम। ओम भगवते श्री दुर्गादेव्यै नमः। रक्त चंदन सिंदूर। ओम सिंदूरंग सर्व साध्वीनां भूषणाय विनिर्मितम गृहान वरदे देवी भूषणानि प्रयच्छ मे इदं सिंदूराभरणम। अक्षत। ओम अक्षतम धान्यजं देवी ब्रह्मणा निर्मितं पुरा प्राणदं सर्वभूतानां गृहान वरदे शुभे। फूल। ओम चलत परिमला मोद मद्दालिगण संकुलम आनंद नंदनोद्भूतं दुर्गायै कुसुमं नमः। एतानि पुष्पाणि ओम भगवते श्री दुर्गादेव्यै नमः। बिलपत्र। ओम अमृतोद्भव श्री वृक्षं। बिल्वपत्रम सुरेश्वरी द्रोण पुष्प वो सफेद लिया। ओम ब्रह्म विष्णु शिवादीनां द्रोण पुष्पं सदा प्रियम तत्ते दुर्गे प्रयच्छामि सर्वकामार्थ सिद्धये इदं द्रोण पुष्पम। एतानि गंध पुष्प धूप दीप तांबूल यथा भाग नानाविध नैवेद्यानि। ओम दुर्गे दुर्गे महामाये सर्वशक्ति स्वरूपिणी त्वं काली कमला ब्राह्मणी त्वं जया विजया शिवा त्वं लक्ष्मीर विष्णुलोकेषु कैलासे पार्वती तथा सरस्वती ब्रह्मलोके चेन्द्राणी शक्रपूजिता वाराही नारसिंही च कौमारी वैष्णवी तथा त्वमापः सर्वलोकेषु ज्योतिस्त्वं ज्योतिरूपिणी जोगमाया त्वमेवासि वायुरूपा नभस्थिता सर्वगंध वहा पृथ्वी नानारूपा सनातनी विश्वरूपे विश्वेशे विश्वशक्ति समन्विते प्रसीद परमानंदे दुर्गे देवी नमोस्तुते। नाना पुष्प समाकीर्णं नाना सौरभ संयुतम पुष्पांजलिं च विश्वेशी गृहान भक्तवत्सले एक पुष्पांजलि। भगवते दुर्गा देव्यै नमः। कर्पूर में लगाओ। बैटरी देख लियो इसको, ठीक है? बैटरी चेक करते रहे, बाद में रिकॉर्डिंग बंद कर देगा।